हरिः ओ श्रीवेङ्कटेशद्वादशनामस्तोत्रम् अस्य श्रीवेङ्कटेशद्वादशनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः श्रीवेङ्कटेश्वरो देवता इष्टार्थे विनियोगः नारायणो जगन्नाथो वारिजासनवन्दितः स्वामिपुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यः कमलायतलोचनः इन्दिरापतिगोविन्दः चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जयश्रीवेङ्कटेश्वरः एतद्वादशनामानि त्रिसन्ध्यं यः नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान् जनवश्यं राजवश्यं सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात् इति ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटेशद्वादशनामस्तोत्रं सम्पूर्णम्